नाम्नि श्रुतामवनः य किमेतन्नाभिजानं महामादेवचितं विगुणेशभिबन्धुषु तेषां सदैव निःश्वासो धर्मं जायते। कर्म कियं स्वप्रीति किं करोमि किं मनस्ते स्वप्रीति स्वनिश्रम। मार्कण्डे उवाच ततस्तौ विप्रातं समस्तं समाधिनं वैश्य राजोवाच महापुरुषामिकमदसुदत् दुःखाय मे मनसा वरसिताय ददां विना मम तमगतराजस्य राजङ्गे शुक्लेष्वपि जातोऽपि स्वजनजनगतेष्वाहं च ताविन्दोषेऽपि ज्ञानिनो मनुजासतं किं किं तेनैः केवलं यतो ज्ञानिना सर्वे पशुपशुजाय ज्ञानमनुष्याणि तेषां मृगपक्षिणाम् महामाया प्रभावेण संसारस्थिति करणन्तनस्मयपतेः महामाया हरे सम्मोह्यते जगत् ज्ञानविषयं देवी महामाया रचते तया विजते विश्वं जगति चराचरं सैषा प्रसन्ना वरदामृतहेतुभूतासनादे संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरे राजोवाच भगवान् कायसति मामध्यमान् ब्रवीतमुत्पन्नसकर्माचार्येन्द्रज यद्प्रभावात् सा देवी ब्रह्मविदाम्बर ऋषिरुवाच नित्यैव सा जगन्मूर्ति तया सर्वं तदं दावेदसमुत्पत्ते मदाश्रिता मम देवारम्भस्य धर्माभिर्मति सा यदा उपन्ता लोके सर्वे योगनिद्रां जदा विश्वकृते कर्णभीकृते वज्रजयवज्रकल्पान्ते भगवान् गुरुदत्तावसरगुरुविज्ञातमनकेशव विष्णुकर्णबलद्भुतं ब्रह्माण्डमन्तावसनमनिकमिश्वसु ब्रह्मा प्रजापतिः दृष्ट्वा तावसर्वशुक्रं च जनार्दनं विश्वायोगितामेकर्देस्तः विभूतराधारण्यकृतकालं निद्रां भगवतीं विश्वधरां देशोवाच त्वं स्वाहा त्वं सुधा त्वं हि वषट्कारा सुरात्मिका सुधा त्वं शरीरे तदा मात्रात्मिका सा अर्धमात्रात्मिका सन्ध्या सविता त्वं देवी त्वयि धारते विश्वं सुषिते जगते दुर्बलते सर्वदा विशिष्ट विशिष्ट उपास महाविद्या महाविद्या महाजपति महादेवाश्री परितुं सर्वजनत्रयी भावे त्वं श्री समेश्वरी शांति शांति ब्रह्मणो व्यक्तजनमनः उत जगन्नाथ पञ्चवर्षसहस्राणि कर देव तो करना 1 मिनट पहले में यस ओम मध्यम जलजल से विश्व विश्व महात्मा देव उसके सत्ता सागर दुर्गा विश्व जल संजीवन विनियोग धारम। ओम अक्षारमक्षरमक्षरम्। वर्णयाम तव रूपमचिन्तमे। समेत किं चादिवेर्यमसुरक्षयकारिभूरि किं चावेषु चरितानि तवाद्भुतानि सर्वेषु देवसुरदेवगणादिकेषु हेतु समास जगतां त्रिगुणां विदोषे न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूत माव्याकृताय परमा प्रकृते त्वमाद्याय समस्तसुरता समुदीरणेन त्रिदिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणा स च तृप्तिहेतुं प्रवचायसे त्वमत एव जनेष्वधा च या मुक्तिः गुरविचिन्त्यमहाव्रतात्वं अभ्याससे सुनियतेन्द्रियतत्त्वसारे मोक्षादिभिर्मुनिभिरस्तसमस्तदोषे वेद्यासि सा भगवती परमाय देवी शब्दात्मिका सुविमलर्गजुषा निधान बुद्धिगीतरम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वाता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिता किल शास्त्रसारा दुर्गासि दुर्गभवसागर नौरसङ्गा श्रीकैटभारिहृदयैककृताधिवास गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा षट्सहस्रममलं परिपूर्णचन्द्र बिम्बारुकारिकनकोतमकान्तिकान्तम् आद्यद्भुतं प्रणेतमातरुषा तथापि भद्रं विलोकसहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं प्रकुटीकराल मोद्याच्छशाङ्कसदृश च वियन्न सत्य प्राणान् मुमोच महिषासुरतीव चित्रं कैर्जीव्यते कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि को भवती कुलानि विज्ञातमेतदतु नैव यतस्तमेतत् नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदे क्षुधनानि तेषां तेषां शशांसि न च सीदति धर्मवर्ग धन्यास्तयैव निवृतात्मजभृत्यधारा येषां सदा हृदयदा भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्म न्यत्याकृता प्रतिदिनं सुकृते करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकात्रये विबलदा तेन दुर्गे स्मृता शिवीतिमशेषजन्तु स्वस्थै स्मृता मतिमदेव शुभाङ्गदा सीता इन्द्रदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदा चित्ता जगदुपेति सुखं ददैति कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युमधिगम्य दिवं प्रयातो मात्वेति नो नमयतां विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकशोऽसि भस्म सर्वासुरानरिषु यहिरोषि सहस्रं लोकान् प्रयान्तु रिपवोऽपि सहस्रभूता एतं मतिर्भवति तेष्वपि ते दिशाग्नि खड्गा प्रभानि करविस्फुरणेष्वलोके शूलाग्रकान्तिनिरहेण दृशोऽसुराणां धन्नागता विलयमंशुमदिन्दुखण्ड यो ज्ञाननं तव विलोकयतां यदेत दुर्वृत्तवृत्त। तव देविशीलं रूपं तदैतदविचिन्त्यमतुल्यमन्ये वीर्यं च हन्तदेव पराक्रमाण वैरेष्वपि प्रकटितैव दया त्वयेदं केनो भवतु तेज पराक्रमस्य रूपं सौम्यान्यानि रूपाणि ते लोके विजन्ते यानि चार्धघोराणि ते राक्षसुधापुहं खड्गशूलगदादीनि यानि चास्त्राणि ते करपल्लवसङ्गीनि ते स्मारक सर्वदा। ऋषिरुवाच एवं सुतासुरदेवी कुसुमेन्दोद्भवै रजताजगतां धात्रे गन्धां लेपने भक्त्या समस्ते दिव्ये धूपे धूपिता ग्राहप्रसादमुखे समस्तान् समतां सुरान्। देव्योवाच देवतां प्रियतां दर्शन सर्वे इदमस्तु देव्योचु भगवता कथं सर्वं न किञ्चिदविशदे इदहं एतदस्माकं महिषासुराः यदि चाकरो देवस्मास्माकं महेश्वरी संस्कृता स्मृता त्वं लोहे परमात्मा यस्य वदस्विस्तां तस्य पालने तस्य देवी रनादा प्रसन्तां प्रत्यगे प्रसन्नातं वेदा सर्वदाम्बिकां। विष्णुवाच यदि प्रसादा देव जगतो देवतां आत्मनां तदेतत्त्वा वदकाली भगवान् यते संभूता सा यदा पुरा देवी देव शरीरेभ्यो जगन्ते पुनः गौरी आत्मसमुदा यदा पदं पदाय नाम दासं रक्षणाय च लोकानां देवानां उगादिनीं चक्षुषो मया ज्ञातं यदा भक्तगदायमिदे। ओम ओम जय श्री मार्गणे प्राणे सावणे मंगले देवी महात्मे चक्रादि नाम विदुर्देदाय श्री दिव्यार्पणमस्तु। ओम अस्य शूलिहरानि चक्रन्दनो सायकं हस्ते दधतिं गरातविलस शीतांशुतुल्यप्रभा गौरी समोद्भवाद्रिजगता मालारभूतामां पूर्वामात्र सरस्वती मनुभजे सम्भालिरे। या देवी सर्वदेशु कान्ति सर्वदेशु लक्ष्मी। या साम्प्रतं ज्योतिते क्षेत्र गच्छन् भगवान् सुमयो स्मेरमोगिं वरदाङ्गुशपाशा भीतिकरं। कात्यायन दृष्टपुरीश्चलाभा विकाशे वक्त्राब्ज विकाशिताशा देवी प्रपन्नार्ति हरे प्रसीदा प्रसीद मातर जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरि देवी चराचरस्य आधारभूता जगदसमेका मयि स्वरूपेण यतस्थितासि अपं स्वरूप स्थितया त्वयैका ताप्यायते कृष्णमलङ्गवीरे त्वं वैष्णवी शक्तिरनन्तबीजा विश्वस्य बीजं परमासि माया समोहितं देवी समस्तमेतत् त्वं वै प्रसन्ना भविमुक्तिहेतुं विद्या समस्ता समेव वेदा श्रिया समस्ता सकला जगत्सु त्वयैकया पूरितममयेतत् काले स्तुतिस्तव्यपरापरोधि सर्वभूतादा देवी स्वर्गमुक्तिप्रदायिनी त्वं सदा सति एका वा भवन्तु परमोक्तयः। सरस्वती सरस्वती संस्थे स्वर्गापदे देवी नारायणी नमस्ते कलाकाशा देवप्रिय प्रणाम प्रदायिनी विश्वस्वभूत शक्ति नारायण नमस्ते सर्वमंगल मंगले शिवे सर्वार्थ साधिके शरणत्र्यंबके गौरी नारायणी नमस्ते। सृष्टि विनाशाय सत्यभूते सनातनी गुणाश्रय गुणमये नारायणी नमस्ते। शरणागत दीनाथा परित्राणाय परायणे सर्वसाधय देवी नारायणी नमस्ते। हंसयुक्ता ज्ञानस्ते ब्रह्मणि ब्रह्माणि रूपधारिणी कोसामञ्चरिके देवी नारायणी नमस्ते। त्रिशूलत्राणसे मां प्रसवानि मायश्री रूपे नारायणी नमस्ते। मयूरेव कोटिवृते मां सत्यधरे कौमारी रूपसंसारे नारायणी नमस्ते। शङ्खचक्रगदा साङ्गयोगेत परमायुधे प्रसिद्ध वैष्णवी रूपे नारायणी नमस्ते। प्रेतुमायुचक्रे दशुन्दरे बालाभिश्री नारायणी नमस्ते। नृसिंहपेरुणकृतत्यापकृतमे त्रैलोक्यमालोकिताडसे नारायणी नमस्ते। किरीटिनी मावजे सहस्रयोन्दरे भद्रवारुणे देवी चन्द्रे नारायणी नमस्ते। शिवदूते स्वरूपेण हत्यतिवामले गोरूपे महारावे नारायणी नमस्ते। नष्टाग्रावदने सुरमालाभूषणे चामुण्डे मधुमदने नारायणी नमस्ते। लक्ष्मी लक्ष्मी महाबुद्धे सत्य पुष्टे सुदे ध्रुवे महाराधे महाविद्या नारायणी नमस्ते। मेरे सरस्वती वरे भूति ब्राह्मणे तामसी नीते त्वं प्रसीदे नारायणी नमस्ते। सर्वस्वरूपे सर्वे सर्वसंसर्वते महेश्वरे नमो देवी दुर्गे देवी नमस्ते। एतद्देवतनं सौम्यादिलोचन भूषितां पादन सर्वविदेभ्यः कात्यायनी नमस्ते। ज्वालाग्रावत्युग्रे महिषासुरसूदन दूषणपादन देवी देवी भद्रकाली नमस्ते। हेनसदैत्यां शासि समीपपुरे जगत् साकण्ठपादनो देवी पार्वती असुरासुरार्थे चतुरस्ते कौचल सुवाय खड्गभूत चण्डिके त्वां नतां वयम्। रोगानशिषान् तुष्टा रुष्टा तो कामां सकलान् भीष्टां त्वामाश्रितानां विपन्नराणां त्वामाश्रिताया श्रितां प्रयान्ति। एतत्कृतं यत्कथनं त्वयाद्य धर्मद्वेषां देवी महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वां विकेतत् प्रकरोति गौण्या। विद्यासु शास्त्रेषु विवेकदीपे स्वादेषु वाक्येषु च गतोधन्या। ममत्वगर्भेति महान्तकारे विभ्रामयते तदेव विश्व रक्षांसि यतो हरिशासनागा यत्र रयोदस्यु बलनि यत्र दावनलो यत्र तथा मध्ये तत्र स्थिता त्वं परिपासि विश्वं। विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका नारयसि विश्व विश्वेश वन्द्या भवति भवन्ति विश्वासयाये परिवर्ति नम्रा। देवी प्रसीद परिपालय नो हृविदे नित्यं यथा सुरवदा दधुनैव सद्य। पापानि सर्वजगतां प्रशमं नयाशु। उत्पादपादपदमलं। प्रणतानां प्रसीदत्वं देवी विश्वत्याग्नि त्रैलोक्यवासिनां लोकानां वरदाभव देवी वच वरदां सर्वणा यवरम्यमनसिचिदयन्तमरुद्धमयाशामि देवावचो सर्वावादा प्रश्नन्ते लोके सकलेश्वरि विमुक्त्याकार्यमसुखं विनाशं देवी वाचा प्रश्निते प्राप्तशाब्दमेघेतुमशम्भजेवानवदतिमासरो नन्दियो प्रियज दशोदागम समादसोनाशि विन्यासिनिवासि परपितरत्रैरपेण दुर्गा देवी देवी ख्यातम भविष्यति पुनश्चाहं यदा भीमरूपकृताय वाचले रचनवैशामुनि नामधारणकर्णं सर्वे सुचन्द्रमूर्धयः भीमा देवी विख्यातं धन्वेनां भविष्यति निदारुणकास्तैलोक्ये महाभारतं कृष्णदाम राम राम कृत्वा श्रीकृष्णकृत्वा श्रीकृष्णदायवधिष्यामि मासुरं भ्रामरेति च मां लोकास् तदा शोषन्ति सर्वदा यदा यदा बाला भविष्यति तदा तदा करिष्यामि शब्दम्। ॐ स्वस्ति श्री वाग्गणपति सावणिके वरवन्दरे देवी महात्मे देव्यस्तु श्री दुर्गार्पणमस्तु। ध्यानम् ॐ विद्युदाम समाप्रभा मृगपते स्कन्दस्थिता भीषणां कन्याभिर्वाहेन विलसस्ताभिरासेविताम् अस्त्रेशानगदासिखेन विशिखां शापाङ्गुलां तर्जनीं बिभ्रामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ओम देवी वाचवेवी सर्वै सर्वां वेदं समाहितं संस्कृतं वादां नाशं शंस्यं मधुकैटं नाशं जामं जासुरघातं वेदं अष्टाम्यं चतुर्दशां नव्यं न तेषां भविष्यति न योजनं शत्रुतो न न शस्त्रानलो योगात् तस्मै नमः धर्मे गतिम शुभाम ओम ध्यानम ओम बालार्कमण्डलाभासां जतर्बाहुं जडोचनां आशाङ्कुशवराभेदे शिवां भजे। ओम श्रीवाचदगतं भगवदेवात्मकं प्रवासा देवी तन्त्रात्रेय विदर्देवी देवकृष्णमाय ददातमी श्रीवशजते भोजयति महिला च मयि जागृतमयि बालशरणं परमेश्वरे हरदा शरणं भवसर्गा वरदा वर्गनिवास इति दर्शश्रुत्वा सुदनाथ प्रणिपतिभागवतम् निर्मति मध्यरदाच प्रणजगं ददतमसे दास विश्वमावृतदर्शनात्मकं पुलिसदा सजवतपदेवदेवी देव्याकृतो बुद्धिमयीमरणक्षेत्रपुष्पतपैः निराहारतावनसु एवं समाराध्य तब ज्ञानम भविष्यति मार्कण्डेय। इति दत्त्वा देवदेवदां बहुमान्तरिदासद्यो भक्त्यादामृष्टा एवं देव्या वरं लब्धा सुरदा चतुर्यशव सूर्याजन्मसमाजाद सावणिर्मिता मनुः एवं देव्या वरं लब्धा सुरदा चतुर्यशव सूर्यजन्म समाजाद सावणिर्मिता क्लीं ओम स्वस्ति श्री मार्कण्डेय प्रणव श्रावणी देवी आत्मे श्रुत वैश्वर वरप्रधाम नाम त्रयोदश स्वस्ति दुर्गार्पणमस्तु। ओम नमः चंडिकाय नमः चंडिकाय नमः चंडिकाय नमः चंडिकाय ओम नमः चंडिकाय नमः। लघु विराम। श्री राम।